अस्तु मन्यः मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणः सेव्यतामक्षयो धीराः सर्षिये चामृताय च। नमः परमात्मने। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः च मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। प्रकरणस्यास्य वर्गस्यास्य अस्माकं क्रमे द्वाषष्टितमः पाठः गतपाठः प्रवृत्तः। तत्र वयं देहस्थपञ्चवायूनां नामानि पठितवन्तः। नभस्वद्वातपवनपवमानप्रभञ्जनाः इति। नैव, वायोः इमानि अवशिष्टानि नामानि आदौ पठितवन्तः, नभस्वान् इत्यादीनि। ततः परं देहस्थपञ्चवायूनां नामानि पठितानि। प्राणोपानः समानश्च उदानव्यानौ च वायवः शरीरस्थाः इमे इत्युक्तम्। तदनन्तरं आ, इदानीं तावत् अस्माकं क्रमे अ, अस्य वर्गस्य 63तमः पाठः आरब्धः भवति। तत्र इदानीम् आदौ तावत् पञ्चवेगस्य नामानि पठामः। वेगः इति भवति खलु। एकक्षणम्। तत्र एकक्षणम्। हा, सम्यक्। तर्हि अहं फलकं दर्शयामि। शेर्। वेगानां नामसु अत्र उक्तम्। रंहस्तरसीतु रयस्यदः जवः इति। रंहश्च तरश्च। रंहस्तरसी रंहस्तरस् इति शब्दद्वयं सकारान्तं नपुंसकलिङ्गे भवति। इतरेतरयोगद्वन्द्वव्यवस्थया ज्ञायते यत् शब्दद्वयमपि नपुंसकलिङ्गे अस्ति। रयः स्यदः जवः एते च अन्ये त्रयः शब्दाः सन्ति। क्रमशः पश्यामः। तत्र रंहः इत्यस्य व्युत्पत्तिरुच्यते रमते अनेन। रम धातुः अस्ति। रमुक्रीडायाम् इति। रमेर्हुक् च इति उणादिसूत्रं किञ्चन अस्ति इति असुन् हुगागमश्च। नाम रम् धातोः असुन् प्रत्ययः तस्य किमवशिष्यते? अस् प्रत्ययस्य धातोः हुक् हुक् इति आगमः भवति। हुक् इत्यस्य हकारः अवशिष्यते। तर्हि रम् रम् ह हुक् कित् अस्ति खलु। तर्हि रंह इत्येतस्य अन्तावयवः
एषः हुक् भवति, हुकः ह अवशिष्यते। तर्हि रम् ह अस्, मकारस्य अनुस्वारः नष्टापदान्तस्य झलि इत्यनेन रौंह अस् रौंहस्, सस्य ऋत्वविसर्गे सति रौंहः इति रूपं सिद्धं भवति। अन्य अन्यः अपि व्युत्पत्तिप्रकारः उच्यते रौंहति अनेन, नाम येन रौंहति इति रहि गतौ गत्यर्थकः धातुः अस्ति, इदित् धातुः अस्ति, इदित्वान्नुं भवति, अनुस्वारः भवति रौंह असुन्, अत्रापि असुन् प्रत्ययः भवति रंहस्, सस्य ऋतुविसर्गे सति रंहः रंहसि, नाम एकवचने रंहः रंहसि रंहांसि एवं रूपाणि भवन्ति मनसि शब्दवत् इति। अग्रिमः शब्दः अस्ति तरस्। तत्र तरन्ति अनेन, नाम क्रीडार्थमपि वेगः अपेक्षितः, गत्यर्थमपि वेगः अपेक्षितः, क्वचित् तरणे अपि वेगः अपेक्षितः, तस्य एकं नाम तरस् इत्यपि अस्ति। तर्हि तृ प्लवनसन्तरणयोः इति धातोः असुन् प्रत्ययः भवति, धातोः गुणः भवति रपरः, तर अस् तरस्, तरः तरसि तरांसि इत्यादीनि रूपाणि भवन्ति। ततः रयः इत्यस्ति खलु अग्रिमः शब्दः, तद्विषये कथयति। ऋणाति अनेन, तत्र रीगतिरेषणयोः इति, गत्यर्थकः रेषणार्थकः च एषः क्रियादिगणस्थः धातुः। रच् अनेन, तत्र अच् इति प्रत्ययः भवति करणार्थकः, अनेन ऋणाति अनेन इत्युक्तं खलु। तर्हि री धातोः गुणः अयादेशः भवति इति स्वामी मुकुटश्च कथयति तन्न इति कथयति। कुतः? कर्णे ल्युटो बाधकस्य सत्वात्, कर्णे यः ल्युट् अस्ति सः बाधकः भवति अचं प्रबाध्य, अतः ल्युट् स्यात्। तर्हि प्रकृते रयणम् इति स्यात्, रयः इति न स्यात्, भवतु खण्डनविषयः। ग्रन्थकारमतविषयः अस्ति पुंसि संज्ञायां घः प्रायेण इत्यनेन घः प्रत्ययः अत्र वक्तव्यः, अच् मास्तु, घ इत्यस्य अवशिष्यते, ततः धातोः गुणः अयादेशः च क्रियते, ततः रयः इति रूपं सिद्धं भवति। रयते अनेन वा, रय गत्यर्थकः धातुः अस्ति, सः धातुः स्वीकृतश्चेदपि पुंसि संज्ञायां घः प्रायेण इत्यनेन घः प्रत्ययः तत्र भवति इति भावः। अग्रिमः शब्दः दृश्यते। महोदय महोदय अत्र महोदय ऋण ऋणाति इति को अर्थः महोदय ऋणाति अनेन। गच्छति वेगेन, अनेन येन अस्तु वेगेन गच्छति सः वेगः रयः इति। अस्तु। नमस्कारः। हा, अन्यः। क्षम्यतां महोदय, समापयतु कृपया। वदतु वदतु। तत्र धातुः अस्ति री गतिरेषणयोः इति अर्थे वा महोदय? आम्, गत्यर्थकः रेषणार्थः च। रेषणार्थः इत्युक्ते किम् अस्ति महोदय? रेषणं द्रष्टव्यमस्य ऋष धातुः मूलतः भवति, प्रायः अमरकोशे एतत् कल्पद्रुमे पश्यामि, रेषणं नास्ति। तर्हि ऋषधातुः द्रष्टव्यः, सः गत्यर्थकः एव अस्ति वा इति। तत्र अष्टाध्यायी.com मध्ये पश्यति वा एकवारं। ऋषधातुः कस्मिन् अर्थे? पश्यन्ति अस्मि। रि इति धातु महोदय। लुभ ऋषि ऋषः इति किमपि सूत्रमपि अस्ति वा? री इति धातु क्रियादिगणीयधातु प्लुवादिगणे अस्ति। अपि च रेषणम् इत्युक्ते हिंसा इति लिखितं महोदय। अस्तु, हम्म, हिंसार्थे अपि अस्ति। ऋषरिषः तत् सूत्रमेकमस्ति खलु।
ऋष। गत्यर्थक धातु अस्ति किल गति अस्ति इति कारणात् गत्यर्थक धातु न भवति वा? आम्, गत्यर्थकः तु अस्ति द्रष्टव्यम्। अस्ति एव किल। कः कः? री धातु अस्ति किल। हा, धा धातुपाठे द्रष्टुम्। एक- ऋष, अच्छा, धातुपाठे द्रष्टव्यं खलु। ऋष इति धातुः नास्ति वा कोऽपि? अस्ति खलु हिंसार्थकः, एतं वदन् अस्मि। री अपि अस्ति न धातु नास्ति वा? एतत्तु केवलम् अस्ति परन्तु गति नास्ति न। री धातु अस्ति न महोदय, तद् नास्ति वा? रयः इत्यत्र री धातुः अस्ति। अस्तु। सः अर्थद्वये अस्ति, गतिरेषणयोः इत्युक्तं खलु। हा हा। गतिः इति एकः अर्थः, रेषणम् इति अपरः, हिंसा इति अर्थः। रेषणं किं भवति इति खलु भवती पृष्टवती। ओ एवं ऋष धातुतः अस्ति वा? अस्तु हा, अस्तु। न, प्रश्नः एषः एव आसीत् खलु, रेषणं किं भवति इति। हा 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 हा, रेषणम् रेषणं नाम इत्युक्ते हिंसा इति वा। ज्ञायते। अस्तु महोदय। महोदय रयते अनेन वा इति अपि समानः आमाम् ऋणेन गच्छति। आमाम्, ऋणाति अनेन रयते अनेन समानः अर्थः। अस्तु महोदय, अत्र महोदय तु इति अव्ययम् अवधारणे, वेदिता। अवधारणार्थ, तस्य अस्तु अन्ये अर्थाः अपि भवितुमर्हन्ति। अवधारणार्थोऽपि भवति, निश्चयार्थ। अस्तु अग्रिमः शब्दः स्यदः इति। तत्र उच्यते स्यन्दते अनेन इति। तत्र स्यदो जवे इति घञन्तो निपातितः स्यन्दधातुः अपि गत्यर्थकः अस्ति प्रायः। तस्मात् धातोः, नाम एतत् सूत्रमस्ति अष्टाध्याय्याः, स्यदो जवे। तत्र नकारः अस्ति परन्तु निपातनवशादेव नकारः लुप्यते। स्यद् अपि च घञ् प्रत्ययान्तः एषः सूत्रे निपात्यते, तावते निपातनात् एषः शब्दः तत्र साध्यते इति भावः, वेगः इत्येव अर्थः। जवः इति अग्रिमं नाम। जु इति सौत्रः धातुः, क्वचित् सूत्रे पठितः। द्विचङ्क्रम्य दन्द्रम्य इत्यादि सूत्रमपि एकमस्ति, तत्रापि एषः दृश्यते इति चिन्तयामि। अस्मात् हा, ऋदोरप्, अनेन सूत्रेण ऋदोरप् नाम ऋत् उतः च अप् नाम उकारान्तात् च धातोः अप् प्रत्ययः भवति। चवर्गादिः एषः धातुः अस्ति। अतः जु गुणः अवादेशः जवः इति सिद्धं भवति। ततः उच्यते आम्, जवो वेगवति त्रिषु। तत्र एतत् खण्डनमेव अस्ति खलु। जवो वेगवति त्रिषु पुल्लिङ्गस्तु भवेद्वेगे चौण्ड्रपुष्पे जवा स्मृता इति मुकुटः। मुकुटाचार्येण वदति, वस्तुतः रङ् आदिष्वपि भावव्युत्पत्तिरेव न्याय्या पञ्चवेगस्य। अस्तु, मुकुटविषयः त्यज्यते। अन्तिमपङ्क्तिः दृश्यताम्। रंह आदिषु भावव्युत्पत्तिरेव न्याय्या। अनेन इति करणव्युत्पत्तिः कृता खलु, परन्तु तत्र भावार्थकः ग्राह्यः। ते ते प्रत्ययाः भावार्थे नाम क्रियार्थे ग्राह्याः इति विवक्षा अत्र अस्ति अन्तिमपङ्क्तेः। अग्रिमं पद्यांशं स्वीकुर्मः। महोदय स्यन्द् इति धातु प्रस्रवणे इत्यर्थे अत्र। प्रस्रवणार्थे, प्रस्रवण हा, गत्यर्थः अत्र प्रस्रवण। अत्र अत्र स्यन्दते अनेन इत्युक्ते प्रायः साक्षात् प्रस्रवणार्थः नास्ति चेदपि तर्हि गत्यर्थः एव स्वीकरणीयः स्यात्। प्रस्रवणपरतया सङ्गतिः अस्ति चेत् तथा सङ्गतिः करणीया।
यथा स्रावे अपि जलस्रावः वा अथवा यत्किमपि तत्रापि कश्चन वेगः स्यात् एव। यदि भावार्थः स्वीकृतः तर्हि तु प्रस्रवणमेव वेगः इति अर्थः भविष्यति। स्यन्दते अनेन इति यदि, तर्हि अनेन यस्य कस्यापि स्यन्दनं प्रस्रवणं जायते सः अपि वेगः, तथापि भवितुमर्हति, तथापि दृश्यते लोके। बहुविधानां स्रावाणां मूले वेगः अपि कारणं भवति। वायोः वेगः वा अथवा यान्त्रिकः वेगः वा यत्किमपि, एवं सङ्गतिः करणीया। अस्तु। इदानीं तत्र शैघ्र्यस्य अथवा शीघ्रतायाः एकादश नामानि अग्रे पठ्यन्ते। तदर्थम् अग्रिमं न अस्य पद्यस्य द्वितीयां पङ्क्तिं पठामः। चतुष्षष्टितमस्य पद्यस्य अथ शीघ्रं त्वरितं लघु क्षिप्रमरन्दुत द्रुतं। तत्र जवः इति पृष्ठे गतं खलु, पूर्वं गतम्। 1 2 3 4 5 6 7 8, 1 2 3 4 5 6 7 8। हाँ, वस्तुतः श्लोकः एवमस्ति, जवोऽथ शीघ्रं त्वरितं, जवोऽथ शीघ्रं त्वरितम्। अत्र एकः पादः सम्पन्नः भवति, परन्तु अस्य पादस्य एकः शब्दः तत्र वेगनामसु पूर्वं गतः। लघुक्षिप्रमरं द्रुतम्, एषः अन्यः पादः। अष्टाक्षराणाम्। तर्हि नाम वेगनामानि उक्तानि, इदानीं शैघ्र्यस्य नामानि उच्यन्ते। वेगः शीघ्रतापेक्षया भिन्नः, अथवा शीघ्रम् इति वेगापेक्षया भिन्नम्, अतः पृथक् एतानि परिगणितानि। सः विचारः कदाचित् व्याख्यात्रापि क्रियेत। हा, किं कथयति, रङ्ः आदयः सवेगगतिवचनाः। रंहः इत्यादयः ये शब्दाः पूर्वं पठिताः ते वेगसहिताः गतिवचनाः सन्ति। शीघ्रादयस्तु धर्मवचनाः एव। नाम शीघ्रादयस्तु तत्र सवेगगतिविशेषस्य धर्मवाचकाः सन्ति। अतएव शीघ्रं पचति इति प्रयोगः, न तु जवं पचति वेगं पचति इति प्रयोगः न भवति। शीघ्रं पचति इति प्रयोगः, नाम सूक्ष्मः भेदः अस्ति अनयोः मध्ये इति वदन्ति, इति केचन कः वदन्ति। कः भेदः महोदय, लघुरूपेण वक्तुं शक्नोति वा? नाम सः वेगः अस्ति, वेगस्य नामानि पूर्वं पठितानि। एतानि तु वेगयुक्ता या गतिः अस्ति तादृशगतिं कथयन्ति एते। इति केचन वदन्ति इति एषः वदन् अस्ति। प्रायः वेगः अन्तःकरणे अस्ति, शीघ्रं बहिः दृश्यते वा? मनोवेगः इति वदन्ति, मनोशीघ्रम् इति न वदन्ति किल? न तदपि, परन्तु वेगः तु मनसः एव न, बहुविध भौतिकानाम् अन्येषामपि स्थूलवस्तूनामपि वेगः भवितुमर्हति। अस्तु, अग्रे किञ्चित् पठामः। किं कथयति, वस्तुतस्तु रंह प्रभृतयः वेगाख्यगुणपराः। नाम रंह इत्यादयः ये शब्दाः सन्ति ते वेगाख्यः यः गुणः अस्ति तं गुणं कथयितुं प्रयुज्यन्ते। शीघ्रादयस्तु कालाल्पत्वपराः। शीघ्रादयः ये सन्ति ते कालस्य अल्पत्वं कथयन्ति इति भावः। शीघ्र महोदय, पूर्वस्मिन् श्लोके रम्भ तरसि नपुंसकलिङ्गे हम्म, रयः स्यदः पुंसि इति वा? आमाम्। अस्ति। तु इति केवलं कदाचित् पादपूर्त्यर्थमपि स्वीक्रियते, कदाचित् पादपूर्ति। निश्चयार्थे अपि स्वीक्रियते, अवधारणम्। अस्तु अस्तु।
हा, अत्र पश्यन्तु, एतेन स्पष्टम् उक्तमस्ति। अत्र पश्यन्तु, उपरि कदाचित् यदि स्पष्टता नास्ति चेदपि एतां पङ्क्तौ, एतस्यां पङ्क्तौ सूक्ष्मतया तत्र उक्तं वर्तते। किम्? वस्तुतस्तु रंः प्रभृतयः वेगाख्यगुणपराः, नाम वेगाख्यः यः गुणः अस्ति तद्गुणवाचकाः एते शब्दाः रंहस् इत्यादयः सन्ति। शीघ्रादयस्तु गुणवाचकाः न सन्ति, नाम वेगः एकः कश्चन गुणविशेषः इति एषः कथयन् अस्ति। शीघ्रादयस्तु कालाल्पत्वपराः, नाम न्यूने काले, कालस्य अल्पत्व विषये एते प्रयुज्यन्ते। के शीघ्रादयः नाम न्यूने काले कुर्वन्तु, शीघ्रं करोतु, कोऽर्थः नाम न्यूने काले करोतु। वेगेन करोतु इति तत्र कालविवक्षा न भवति, नाम यत् कार्यमस्ति तद् तीव्रगत्या करोतु, वेगेन करोतु इति तत्र विवक्षा, इति तत्र अर्थः भवति। तत्र कालाल्पत्वविवक्षा न भवति। झटिति झटिति 5 निमेषेषु ओदनं पचतु, तत्र शीघ्रादयः, झटिति शीघ्र इति वा। यत्र परन्तु समयस्य वेगेन पचतु, तत्र कालाल्पत्वं न भवति। भवान् समयं स्वीकरोतु, परन्तु यत्किमपि कुर्वन् अस्ति तत् वेगेन करोतु इति भेदः। हा, किं वदति? मन्दवेगेन इत्यपि भवति खलु, शीघ्रवेगेन मन्दवेगेन। हा, तथापि दृश्यते, श्रूयते। न, वेगः लो स्पीड् इति यथा अन्यत्र स्पीड्, वेगः स्पीड् इति भवति। लो स्पीड्, हाई स्पीड्, मीडियम स्पीड्। अतः तत्र गतिः नाम तदेव गतिविशेषः एव विवक्षितः भवति वेगेन। नाम एते एते तु कालाल्पत्वं बोधयन्ति शीघ्रादयः। वंशीजी भवती अपि किमपि वदन्ती आसीत्? आमां महोदय, तत्र अस्तु, उत्तममस्ति। शीघ्रम् इति शब्दः यत्र समयस्य क्लेशः अस्ति तत्र वक्तुं शक्नुमः इति प्रायः इति मम अवगमने अस्ति। वेगः तु वेगेन गच्छतु इत्येव तत् भेदः अस्ति, समयस्य क्लेशः नास्ति, वेगेन गच्छतु इत्येव प्रायः मम अवगमने अस्ति इति। सम्यक् वा महोदय? हा, तथैव तथैव भवतु, सम्यक्। शब्दान् पश्यामः। शीघ्रं, क्षम्यतां महोदय, अत्र महोदय परा इति इत्यस्य को अर्थः महोदय? कस्य? वेगाख्य गुण पराः, पुनश्च काल अल्पत्व पराः। पराः इत्युक्ते महोदय किम्? पराः नाम तत्सम्बद्धाः। तत्सम्बद्धः। अस्तु। शिङ्घति व्याप्नोति, शिघि आघ्राणे इति धातुः अस्ति, इदित् नुम् भवति। शीघ्रादयश्च इति रगन्तो निपातितः। एकक्षणम्। शीघ्रादयश्च नाम क्वश्चन् मार्क् स्थापितवान् अस्ति, कः स्थापितवान् इति न ज्ञायते, सम्पादको वा अथवा व्याख्याता एव। उणादिषु पश्यन्तु, एतत् सूत्रमस्ति वा न वा पश्चात् अग्रे। महोदय क्षम्यतां महोदय, अहम् अन्वेषणं कृतं महोदय। तत्र उणादि प्रत्ययेषु रक् इति प्रकरणं महोदय द्वितीयाध्याये अस्तु, सूत्रमस्ति वा तत्र एतद् वदतु। रक् तु नास्ति अस्ति। महोदय, तत्र सूत्रं नास्ति महोदय तस्मिन् प्रकरणे। तद् अतएव अत्र प्रश्नवाचकश्चिह्नम् आम् आम् अस्ति। आम्। परन्तु उणादीनां बहुलग्रहणसामर्थ्यात् शीघ्र इत्यादयः केचन शब्दाः अपि रकः प्रसङ्गे निपातयितुं शक्यन्ते इति सिद्धान्तः तु अस्ति। तत् क्रमेण कौमुदीं यदा पठामः तदा ज्ञायते। भवतु, नाम सर्वात्मना शीघ्रादयश्च रगन्ताः न भवन्ति इति वक्तुं न शक्यते। बहुलग्रहणसामर्थ्यात् एतेपि भवितुमर्हन्ति। परन्तु सः विषयः एतेन व्याख्यात्रा अत्र स्पष्टीकरणीयः, अथवा कुत्रचित् पाठभेदः स्यात्, अथवा क्वश्चन् मार्क् संस्थाप्य भ्रमः न उत्पादनीयः।
अतः मम बुद्ध्यनुसारम् एवं समाधानम् अत्र वदामि। भवतु। अग्रे किं कथयति? शीघ्रं नलदे चक्राङ्गे क्लीबं द्रुतगतौ त्रिषु इति। हम्म। मेदिनीकोशे ते पर्यायशब्दाः उक्ताः वर्तन्ते। शीघ्रशब्दः नलदार्थे भवति, चक्राङ्गार्थे भवति नपुंसकलिङ्गे, द्रुतार्थे नाम शैघ्र्य, द्रुतगतिः नाम शीघ्रगतिः अर्थे त्रिषु अपि लिङ्गेषु भवति इति कथयति। त्वरितं, त्वरते स्म, ञत्वरा सम्भ्रमे, ञ इत्यस्य इति संज्ञा भवति, आ इत्यस्य अपि इति संज्ञा भवति, त्वर इति अवशिष्यते। गत्यर्थः कर्मकश्लेषशिंस्थाः सर्वसजन गृहजिरेतिभ्यश्च इत्यनेन क्तप्रत्ययो भवति। अतः त्वरता, ततः अग्रे कथयति रुष्यमत्वरसङ्घुषा स्वनाम् इति वेट् नाम विकल्पेन इडागमः भवति। इडागमपक्षे तु त्वर इत त्वरित इति रूपं सिद्धं भवति। त्वरितं वेग तद्वतोः इति हेमव्याकरणे हेमकोशे एवम् उक्तमस्ति। नाम वेग अपि च वेगवान् यः अस्ति उभयोः अर्थयोः त्वरितशब्दः प्रयुज्यते। इडभावे तूर्णं नाम इट् न भवति यस्मिन् पक्षे तस्मिन् पक्षे तु त्वरधातोः क्तप्रत्ययः तस्य त अवशिष्यते। ज्वरत्वर इत्यनेन ऊठ् भवति, तदनन्तरं तदाभ्याम् इति नत्वं भवति, रसाभ्याम् इति णत्वं भवति। नाम तूर्णं कथं सिद्ध्यति तत्सम्बद्धानि सूत्राणि यत्र सन्ति पश्यन्तु रिक्ते काले। ज्वरत्वर इति सूत्रस्य बोधः अस्ति चेत् प्रक्रिया अत्र अवगम्यते। तूर्णमपि यत्र पठितमस्ति अग्रे अस्ति। त्वरधातोः क्तप्रत्यये सति इडागमः यस्मिन् पक्षे न भवति तस्मिन् पक्षे तूर्णम् इत्यपि सिद्धं भवति इति। लघिगतौ, लङ्घते इति तु धातुः अस्ति। लङ्घि बह्योर्नलोपश्च इति कुप्रत्ययः। तत्र इदित्वान्नुमागमः यः प्राप्तः भवति तस्य लोपः अपि भवति, कुप्रत्ययो भवति। लघ् लङ्घ् कु लङ्घ् उ नलोपः, लघ् उ लघु इति रूपं सिद्धं भवति। अग्रे कथयति लघि शोषणे इति मुकुटस्थः प्रमादः, मुकुटेन एवम् उक्तं तत् तु न स्वीक्रियते। अस्तु। हा, एषः सर्वः अपि तत्र खण्डनविषयः। लघुगुरुमनोज्ञ इत्यादि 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 मुकुटस्य खण्डनं प्रयोगात् एतावत् पर्यन्तमस्ति, त्यज्यते। क्षिप्रं, क्षिप्रप्रेरणे स्फायितञ्चि इति रक् नाम क्षिपधातोः रक् प्रत्ययः भवति। क्षिप्र क्षिप्रा तर्हि क्षिप्रम् इति रूपं सिद्धं भवति। अग्रे अस्ति अरं, क्षिप्रं क्षिप्रं, हा एकक्षणं, हा क्षिप्रम् अरम्, अरम् इति अस्ति। अरमपि शैघ्रस्य नाम अस्ति। शीघ्रम् इत्यस्य पर्यायशब्दः अस्ति। तत्र कथं व्युत्पत्तिरुक्ता? रुच्छति, ईर्यति वा, ऋगतौ इति धातोः पचाद्यचित्तेन अच भवति। ऋ अ गुणः, अर् अ अरः, अरम् इति रूपं सिद्धं भवति। अग्रे किं कथयति? हा, एतद् अव्ययमपि अस्ति इति किमपि प्रतिपादयति, पश्यन्तु। अरमङ्गे रथाङ्गस्य शीघ्रगयोरपि इति शाश्वतः, शाश्वतः कश्चन अस्ति वा अथवा ग्रन्थः अस्ति वा द्रष्टव्यम्। हा, एवं पर्यायशब्दाः अपि पठिताः सन्ति एतस्य। अलम् इत्यव्ययस्य वालमूल इत्यादिना रेफपक्षे तु अरम् इति अव्ययमपि। तत्र वारमूल इत्यादिना रेफपक्षेण, वारमूल इति वार्तिकद्वारा तत्र रेफः भवति, पक्षे लत्वमपि भवति, रेफस्य लत्वमपि भवति, तदा अलम् इत्यपि भवति। तथा चेत् अरमिति अव्ययमपि अस्ति। अलमिति पर्याप्त्यर्थे निषेधार्थे च उच्यते खलु। अतः सः अपि एकः विचारः अत्र कृतः। अप् बाहुलकात् क्लीबत्वमिति मुकुटस्य अस्तः, मुकुटः त्यज्यते, तदपि त्यज्यते, परास्त एतत् सर्वं खण्डनम् अस्ति। महोदय इयं पंक्ति को अर्थः महोदय अरम अंगे हाँ, रथांगस्य अरम् इति शीघ्र शब्दः अङ्गार्थे, रथाङ्गार्थे, शीघ्रार्थे, शीघ्र
गः शीघ्रं गच्छति यः सः शीघ्रगः शीघ्रगार्थे अपि भवति इति भावः। द्रुतं द्रवति स्म द्रुगतौ इति धातोः गत्यर्थः कर्मक इत्यादि सूत्रद्वारा प्रत्ययः भवति। द्रुत द्रुत कित्वात् गुणः न भवति। ततः प्रकृते आम्। मेदिनीकोशस्य उदाहरणं किमपि अथ द्रुतं त्रिषु द्रुतशब्दः त्रिषु अपि लिङ्गेषु भवति। शीघ्रे विलीने विद्राणे शीघ्रार्थे भवति विलीनार्थे भवति विद्राणार्थे भवति। यत्तु मुकुटेन उक्तम् अत्र खण्डनम् अस्ति एतत् त्यज्यते एकक्षणं कुत्र गतम्? भावेक्तः तदेव यत्तु भावेक्तः इति मुकुटेन उक्तं तत् त्यज्यते इतः। तर्हि अग्रे अस्य श्लोकस्य सत्वरं चपलम् इत्यादयः ये शब्दाः सन्ति तान् अग्रे पठिष्यामः। अद्यतनपाठमादाय कोऽपि प्रश्नश्चेत् वदन्तु। महोदय तूर्णम हा अपि च त्वरितं समानार्थकः। समानार्थः अस्ति। अग्रे शब्दः आगमिष्यति सत्वरं चपलं तूर्णं तत्र व्युत्पत्तिं पुनः व्याख्याता न कथयिष्यति अत्रैव उक्तवान् समानः एव अर्थः। प्रकृतिप्रत्ययः स एव परन्तु इडागमः न भवति अस्मिन् पक्षे तत्र तूर्णम् इति भावः। सम्यक्। महोदय गतपाठे विषये एकः प्रश्नः अस्ति, यदि हा समयः तत् अस्ति तर्हि। समूहे स्थापयतु तत्र द्रक्ष्यामः। अस्तु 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 महोदय अस्तु। अन्यः प्रश्नः कोऽपि भवतु। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अस्माकं क्रमे अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 63तमः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमान् शब्दान् आदाय पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। भवतु शुभदिनं सर्वेषां। भवतां नमो नमः।